शिवाद्रणयनी काद्यादनी भैरवी सावित्री नवयौवना शुभहरी साम्राज्यलक्ष्मी प्रदा शत्रुवी वरदेवता भगवती श्रीराजराजेश्वरी श्यामां तामरसारुणधृनयना सोमार्धसूडां जगदे त्राण व्याघ्रकलामुत्करं मुसलाः अस्त्रस्तमुत्रावधिं ये त्वां रक्तकपालिनी शिववरोरुगे वरागणा पावे सन्ततते कथं क्षणमपि प्राणन्ति देहा ध्वजा सिन्दूरारुण विग्रहां त्रणयनां माणिक्यमौलीस्फुरते तारानादगदेकरां स्मितमुखीः माफीनमक्षोरुका वाणिप्यामलिपूर्णरत्नशतघो रक्तोज्ज्वलो विप्रद्यो सौम्या रत्नघटस्थरक्तचरणाः ध्यायेत् पराम् अम्बिकाम्। पुष्परञ्जलि बाबूर्या मूलमन्त्रं मेधादि खलु भेदो प्रचण्डमार्दण्ड भव ब्रह्माते कारण ध्यान कर्मण नयन्दमुच्चरा सर्वहर्तारं निष्कलमिदुं ज्ञानानन्दमयं स्वरूपप्रकाशन्मत्या तन्मयी भूतः सृष्टिक्रमेण द्वादशान्तपतङ्गलिङ्गाबाललाडेवदार्या चन्द्रकोटिशत्रुघ्न निर्यसुधाविण्ड पाण्डुरज दिग्मण्डलं दाता प्राणप्रवाह वर्धमान विनिर्हत अञ्जलिगतं गत्वा लक्ष्यमूर्धो आवाघ्या आभागन स्थापन सन्निधान सन्निरोतन अवகுண்டன लघुवारादम्बिका देवी नमो नमः। निरोधाद्यं दत्त्वा इति स्वाहादन्ते महादेवी सुग्धं वत्स सुस्वागतं विभाव्या इति स्वाहार्घ्यं दत्त्वा स्वामिन् सर्वजगन्नाथिः यावत् पूजा प्रजानकं दावत्वं प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिर्भव इति विन्यस्य मूलेन एकत्वं दत्त्वा मूलेन धेनुमुद्रां प्रदर्श्य मूलेन महामुद्रां परमीहृत्य मूलेन विशेषादि योनिमुद्रां प्रदर्श्य सकृतेन मन्तमूलेन पादयोः पाद्यं स्वदन्तमूलेन मुखे स्वासमनो स्वाहादन्तमूलेन शिरसे अर्घ्यो सकृते स्वाहादन्तमूलेन इति धूपदीपौ दत्त्वा अभ्यङ्गावर्धन निर्मदादिन सनदावानि विभाभ्य पाद्यादि यामार्गणि दत्त्वा चन्दनकृत हेमगौबीर मेघलोकपीठ कुण्डलातिवराणि भीन्द्रवज्राणि मनसा भक्त्या निवेद्या इति पुष्पाञ्जलित्रयेण आत्मदत्ताय नमः। ऐं क्लौं ऐं आत्मदत्ताय नमः। आत्मदत्ताधिपते लघुभारादिम्बिकाय नमः। ऐं क्लौं ऐं विद्यादत्ताय नमः। विद्यादत्ताधिपते लघुभारादिम्बिकाय नमः। ऐं क्लौं ऐं शिवदत्ताय नमः। शिवदत्ताधिपते लघुभारादिम्बिकाय नमः। आचार्यः अस्त्रगण्डा मनोरथमुद्रा सर्वङ्गानि इति सम्पूज्य ॐ ह्रीं बीडशक्तिदेव्यासना नमः। बीडशक्तिदेवी नमः। बीडशक्तायै नमः इति सम्पूज्य इति आवरणदेवतायै नमः इति पूजयेत्। ॐ प्रथम आवरणदेवतायै नमः। द्वितीया आवरणदेवतायै नमः। तृतीया आवरणदेवतायै नमः। चतुर्थ आवरणदेवतायै नमः। पंचम आवरणदेवतायै नमः। षष्ठ आवरणदेवतायै नमः। सप्तमी आवरणदेवतायै नमः। अष्टम देव आवरणायै नमः। नवावरण देवतायै नमो नमः। ददामि आवाहयामि द्यावाज्ञ अर्घ्यं दत्त्वा ॐ साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वमाला अलङ्कृताय लघुवाराध्यम्बिकायाः महिषरूढाय अम्बिकायाः अस्मिन् लघुवाराधि अम्बिकादेव्यै नमो नमः। अर्घ्यदलेन आचार्याः सामानर्घ्यदलेन सर्वासन देवता राघवे केतवे देवता कुम्भं संस्थाप्य। ओम आधारशक्तये नमः। आनन्दाधर्मः धर्माधर्मः ज्ञानाधर्मः वैराग्याधर्मः ऐश्वर्याधर्मः पद्माधर्मः ओम हां सर्वासनाधर्मः ओम हां सर्वमुक्तये नमः। ओम हां सर्वाय नमः। अर्धगादिमहावीर्यं चन्द्रादित्यप्रमत्तनो सिंहिकार्पसम्भूतं तं राहुं प्रणमाम्यः। नगप्रजालवृत्तहे पद्महस्ताय धीमहि तन्नो राहुः प्रचोदयात्। राहुग्रहदेवतायै नमः। ध्यायामि आवाहयामि विद्यावाक्यर्घ्यं दत्ता ओह पलासपुष्पसङ्कासं तारकाग्रमस्तको रौद्रं रौद्रमहाघोरं तं केतुं प्रणमाम्यः। ॐ अस्मत्पदादविद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। केतवे नमो नमः। ध्यायामि आवाहयामि विद्यावाक्य अर्घ्यं दत्त्वा अस्मिन् आचार्यः सङ्गासनदेवतामूर्तये नमः। सङ्गमूर्तये नमः। सङ्गदेवतायै नमः। नानाविध आसनं गुरु आधारशक्ति आनंद धर्म ज्ञान वैराग्याय ऐश्वर्याद पद्माय नमः। सङ्गासनाय नमः। सङ्गमूर्तये नमः। सङ्गाय नमः। पाञ्चजन्याय विद्महे भवामानाय धीमहि तन्नो सङ्गः प्रचोदयात्। आचार्यः सङ्गदेवता इति मूलमन्त्रं जपित्वा ऐं क्लों ऐं पञ्चमी देवी नमः। ऐं क्लों ऐं हरिग्नि देवी नमः। ऐं क्लों ऐं शिवा देवी नमः। ऐं क्लों ऐं हरिगिनी देवी नमः। ऐं क्लों ऐं वार्दालि देवी नमः। ऐं क्लों ऐं वाराहि देवी नमः। ॐ मूलमन्त्रं प्रदर्श्य ऐं क्लौं ऐं लघुवाराह्यम्बिकायै नमो नमः। समस्त देवता एककाले धूपं दीपं निवेदनं निवेदयामि। कर्पूर नीराजनन्तरम् आचमनीं समर्पयामि। इति अग्निहार्यं कुर्यात्। ॐ ऐं क्लौं ऐं लघुवाराही अम्बिकादेवी नमो नमः। நாகா.